అందరికీ నమస్కారం శ్రీ వెంకటేశ్వర కరావలంబ స్తోత్రం ఈ స్తోత్రాన్ని మనకి అందించిన వారు శృంగేరి జగద్గురువులు శ్రీ నృసింహ భారతి స్వామివారు కరావలంబము అనగా కరము అనగా చేయి ఆలంబనము అంటే ఊత అనగా ఆధారము కరావలంబము అంటే చేయూత ఆ శ్రీవేంకటేశ్వరుణ్ణి నీ చేయిని నాకు ఆలంబనగా అందించి నన్ను సర్వకాల సర్వావస్థలయందు కాపాడు స్వామి అని ప్రార్థిస్తూ ఈ స్తోత్రం శ్రీశేషునికేతన దివ్యమూర్తే నారాయణార్చ్యుతరే నయత लीलाकटाक्षपरिरक्षितसर्वलोका श्रीवेङ्कटेश मम देहि करावलम्बं ब्रह्मादिवन्दितपदाम्बुजशङ्खपाणे श्रीमत्सुदर्शनसुशोभितदिव्यहस्ता कारुण्यसागरशरण्यसुपुण्यमूर्ते श्रीवेङ्कटेश मम देहि करावलम्बम् वेदान्तवेद्य श्रीपद्मनाभकमलार्चितपादपद्मा लोकैकपावनपरात्परपापहारिन् श्रीवेङ्कटेश मम देहि करावलम्बम् लक्ष्मीपते निगमलक्ष्य निजस्वरूपा कामादिदोषपरिहारितबोधदायिन् जनार्धन वासुदेवा श्रीवेङ्कटेश मम देहि करावलम्बं तापत्रयं हरविभोरभसान्मुरारे संरक्ष मां करुणया सरसीरुहाक्षा मच्छिष्यमप्यनुदिनं परिरक्ष विष्णो श्रीवेङ्कटेशम देहि करावलम्बम् श्रीजातरूपनवरत्नलसत्किरीटा कस्तूरिकातिलकसोऽभिललाटदेसा राकेन्दुबिम्बवदनाम्बुजवारिजाक्षा श्रीवेङ्कटेश मम देहि करावलम्बं वन्दारुलोकवरदानवचोविलासा रत्नाजहारपरिशोभितकम्भुकण्ठ केयूररत्नसुविभासि दिगन्तराला मम देहि करावलम्बं दिव्याङ्गदाञ्चितभुजद्वयमङ्गलात्मन् केयूरभूषणसुशोभितदीर्घबाहो नागेन्द्रकङ्कणकरद्वयकामदायिन् श्रीवेङ्कटेश मम देहि करावलम्बम् स्वामिन् जगद्धरणवारिधिमध्यमग्नं मामुद्धराद्य कृपया करुणापयोधे लक्ष्मीं च देहि मम धर्मसमृद्धिहेतुं श्रीवेङ्कटेश मम देहि करावलम्बं दिव्याङ्गरागपरिचर्चितकोमलाङ्गीताम्बरावृतततनो तरुणार्कदीप्ते सत्काञ्चनाभपरिदानसुपट्टबन्ध श्रीवेङ्कटेशम देहि करावलम्बम् रत्नाजधाम सुनिबद्धकटिप्रदेशा माणिक्यदर्पणसुसन्निभजानुदेशा जङ्घाद्वयेन परिमोहित सर्वलोका श्रीवेङ्कटेशम देहि करावलम्बं लोकैकपावनलसत्परिशोभिताङ्घ्रि त्वत्पादर्शनदिनेश महाप्रसादात् हाधं तमश्च सकलं लयमाप भूमन् श्रीवेङ्कटेश मम देहि करावलम्बं कामादिवैरिनिवहो प्रिय मां प्रयातः दारिद्र्यमप्यपगतं सकलं दयालो दीनं च मां समवलोक्य दयार्दृष्ट्या श्रीवेङ्कटेश मम देहि करावलम्बम् श्रीवेङ्कटेशपदपङ्कजट्पदेन श्रीमन् रुसिंहयति नारचितं जगत्यां पठन्ति मनुजाः पुरुषोत्तमस्या పరమాం పదవీ మురారే శ్రీ శృంగేరి జగద్గురు శ్రీమన్న శ్రీ శ్రీవేంకటేశ్వర కరావలంబ స్తోత్రం ధన్యవాదము